ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथिता पुराणमुनां मध्ये महाभारतम् भगवती भगवतीमष्टादशाध्यायिनीम् अम्बत्वा अनुसन्दधामि भगवद्गीते भवद्वेषिणीम् सर्वोपनिषद गोदोधा गोपालंदन पार्थो वत्स सुधी दुग्ध गीतामृतम महद वसुदेवसुत कंस चाणूरमर्दनम देवी परमांदम कृष्ण वंदे जगद्गु ओं श्री कृष्ण परब्रह्मणे नम श्रीमद्भगवद्गीता धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः मामका पाण्डवाश्चैव किम कुर्वत सञ्जया न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो गराजन गोविन्दा किं भोगैर्जीविते श्रीभगवानुवाचा